सिन्दूरवर्णाभलोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दीनस्वरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचः त्वमाशु धैर्यमाश्रयात्रवो भयं कदापि न इति प्रभङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पूत्सगूर्चिशोभिना भुजद्वयेन सोदरी निजासि गुग्ममास्थितौ कृतो हि कोसलाधितौ कपीशराजसन्निधौ देहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नागेन्द्रगर्वहारिणं फणिशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणम् गदायुधेन भूषितं किरीटकुण्डलान्वितम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं यभूत् स्वकृत्यतः इमं सर्वं कुजेर्निया पठेत् सुचेतसा नरः कपीशनाथ सेवको भुन्ति सर्वसम्पदा वन्दे सिन्दूरवर्णाभं लोहितं बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे हनुमन् नमः हनुमन् हनुमन् नमः हनुमन् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचः त्वमशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेशलक्ष्मणौ समे शिवं करोत्वरम् शब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपिनद्रक्ष्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणिशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेह
जाति तापहित सुकंठ कार्य साधकम नमामि यातु धतकम नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं रघुतमस्य सेवकं नमामि लक्ष्मणप्रियं दीनशवंशभूषणस्य मुद्रिका प्रदर्शकम् नमस्वदात्मजेन भास्वदात्मया कृता महासहायताय याद्वयोहितं यभूत्स्वकृत्यतः इमं सर्वं कुजनियः पठेत् सुचेतसा नरः कपिशनाथ सेवको भुनक्ति सर्वसम्पदः ओमिति श्री हनुमत्ताण्डव स्तोत्रम् हनुमते नमः हनुमते नमः हनुमन्ते नमः वन्दे सिन्दूरवर्णाभलोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दीनशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचः त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्रवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पूत्सगूर्चिशोभिना भुजद्वयेन सोदरी निजासि गुग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ देहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नागेन्द्रगर्वहारिणं फणिशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणम् गदायुधेन भूषितं किरीटकुण्डलान्वितम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दीनशवंशभूषणस्य मुद्रिका प्रदर्शकं नभस्वदात्मजेन भास्वता त्वया कृता महासहायताय याद्वयोर्हितं यभूत्स्वकृत्यतः इमं सर्वं कुजेनिया पठेत् सुचेतसा नरः कपिशनाथ सेवको भुन्ति सर्वसम्पदा ओमिति श्री हनुमन्ताण्डव स्तोत्रम् हनुमते नमः वन्दे सिन्दूरवर्णाभं लोहितं बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे हनुमन् नमः हनुमन् हनुमन् नमः हनुमन् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं
पक्ष पक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुसंगितं सुगन्धभुक्तवान् हि यो हितं वच त्वमशुधैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रय सूर्यगवाहुलोचनेन पुच्छगुच्छ शोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेष लक्ष्मणौ समे शिवं करोत्वरम् शब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपिशनाथ सेवकं समस्त नीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपिनन्द्रक्षमाकरोत् स्वकार्यसाधक प्रभु प्रचण्ड वेगधारिणं नगेन्द्रगर्वहारिणं फणिशमातृगर्वहितृशास्य वासनाशकृत् विभीषणेन सख्यकृद् विदेह जातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं रघुतमस्य सेवकं नमामि लक्ष्मणप्रियं दीनशवंशभूषणस्य मुद्रिका प्रदर्शकम् नभस्वदात्मजेन भास्वदात्मया कृता महासहायता यया त्वयोहितं हि अभूत्स्वकृत्यतः इमं सर्वं कुजोऽहनियः पठेत् सुचेतसा नरः कपिशनाथ सेवको भुनक्ति सर्वसम्पदः ओमिति श्री हनुमत्ताण्डव स्तोत्रम् ॐ हनुमते नमः ॐ हनुमते नमः हनुमन्ते नमः वन्दे सिन्दूरवर्णाभलोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दीनशरूपभक्षकं समस्तभक्तरक्षकं सुगन्धकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचः त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सूर्यबाहुलोचनेन पूत्सगुच्छिशोभिना भुजद्वयेन सोदरी निजासि गुग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ देहजेष लक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्रगर्वहारिणं फणिशमातृगर्वहितृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेह जातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणम् गदायुधेन भूषितं किरीटकुण्डलान्वितम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं यभूत्स्वकृत्यतः इमं सर्वं कुजोऽहनियः पठेत् सुचेतसा नरः कपिशनाथ सेवको भुन्ति सर्वसम्पदा ओमिति श्री हनुमन्ताण्डव स्तोत्रम्
सिन्दूरवर्णाभं लोहितं बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे हनुमान नमः हनुमान हनुमान नमः हनुमान भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुसंगितं सुगन्धभुक्तवान् हि यो हितं वच त्वमशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रय सुडिगबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेष लक्ष्मणौ समे शिवं करोत्वरम् शब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपिशनाथ सेवकं समस्तनीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपिनद्रक्ष्यमाकरोत् स्वकार्यसाधक प्रभु प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणिशमातृगर्वहितृशास्य वासनाशकृत् विभीषणेन सख्यकृद् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं रघुतमस्य सेवकं नमामि लक्ष्मणप्रियं दीनशवंशभूषणस्य मुद्रिका प्रदर्शकम् नभस्वदात्मजेन भास्वदात्मया कृता महासहायता यया त्वयोहितं हि अभूत् स्वकृत्यतः इमं सर्वं कुजहनीयः पठेत् सुचेतसा नरः कपिशनाथ सेवको भुनक्ति सर्वसम्पदः ओमिति श्री हनुमत्ताण्डवस्तोत्रम् हनुमते नमः हनुमते नमः हनुमन्ते नमः वन्दे सिन्दूरवर्णाभलोहितं बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वच त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पूत्सगुच्छशोभिना भुजद्वयेन सोदरी निजासि गुग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ देहजेष लक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणिशमातृगर्वहितृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत्
सुगन्धकार्यसाधकं नमामि यातुधतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणम् गदायुधेन भूषितं किरीटकुण्डलान्वितम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं यभूत् स्वकृत्यतः इमं सर्वं कुजेऽनुया पठेत् सुचेतसा नरः कपिशनाथ सेवको भुन्ति सर्वसम्पदा ॐ इति श्री हनुमन्ताण्डवस्तोत्रम् ॐ हनुमते नमः वन्दे सिन्दूरवर्णाभं लोहितं बर्भूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे हनुमन् नमः हनुमन् हनुमन् नमः हनुमन् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुषङ्गितं सुगन्धभुक्तवान् हि यो हितं वच त्वमशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आश्रय सूर्यगवाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ विदेहजेश लक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपिशनाथ सेवकं समस्तनीतिमार्गकं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपिनन्द्रक्षमाकरोत् स्वकार्यसाधक प्रभु प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणिशमात्रगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेह जातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधतकम् सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं रघुतमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकम् नभस्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं हि अभूत् स्वकृत्यतः इमं सर्वं कुजेऽनुया पठेत् सुचेतसा नरः कपिशनाथ सेवको भुनक्ति सर्वसम्पदः ॐ इति श्री हनुमत्ताण्डवस्तोत्रम्